ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं षष्ठः स्कन्धः अथ प्रथमोऽध्यायः। राजोवाच निवृत्तिमार्गः कथित आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यदसंसृतिः प्रवृत्तिलक्षणश्चैव त्रैगुण्यविषयो मुने योऽसावलीन प्रकृतेर्गुणसर्गः पुनः पुनः अधर्मलक्षणा नाना नरकाश्चानुवर्णिताः मन्वन्तरश्च व्याख्यात आद्यः स्वायम्भुवो यतः प्रियव्रतोत्तानपदोर्वंशस्तच्चरितानि च द्वीपवर्षसमुद्राद्रिनद्युद्यानवनस्पतीन् धरामण्डलसंस्थानं भागलक्षणमानतः ज्योतिषां विवराणां च यथेदमसृजद्विभुः अधुनेह महाभाग यथैव नरकान्नरः नानोग्रयात् नान्येयात् तन्मे व्याख्यातुमर्हसि। श्रीशुक उवाच न चेदिहैवापचितिं यथांहसः कृतस्य कुर्यान्मन उक्तिपाणिभिः ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतस्तिग्मयातनाः तस्मात् पुरैवाश्विह पापनिष्कृतौ यतेत मृत्योरविपद्यतात्मना दोषस्य दृष्ट्वा गुरुलाघवं यथाभिषक्चिकित्सेत रुजां निदानवित्। राजोवाच दृष्टश्रुताभ्यां यत्पापं जानन्नप्यात्मनो हितं करोति भूयो विवशः प्रायश्चित्तमथो कथं क्वचिन्निवर्तते भद्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्तमतो पार्थं मन्ये कुञ्जरशौचवत्। श्रीशुक उवाच कर्मणा कर्मनिर्हारो न ह्यात्यन्तिक इष्यते अविद्वदधिकारित्वात् प्रायश्चित्तं विमर्शनं नाश्नतः पथ्यमेवान्नं व्याधयोऽभिभवन्ति हि एवं नियमकृद्राजन् शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण शमेन च दमेन च त्यागेन सत्यशौचाभ्यां यमेन नियमेन च देहवाग्बुद्धिजं धीरा धर्मज्ञाः श्रद्धयान्विताः क्षिपन्त्यघं महदपि वेणुगुल्ममिवानलः केचित् केवलया भक्त्या वासुदेवपरायणाः अघं धुन्वन्ति कार्त्स्नेन निहारमिव भास्करः न तथा ह्यघवान् राजन् पूयेत तप आदिभिः यथा कृष्णार्पितप्राणस्तत्पूरुषनिषेवया सध्रीचीनो ह्ययं लोके पन्थः क्षेमो कुतो भयः सुशीलाः साधवो यत्र नारायणपरायणाः प्रायश्चित्तानि चीर्णानि नारायणपराङ्मुखं न निष्पुनन्ति राजेन्द्र सुराकुम्भमिवापगाः सकृन्मनः कृष्णपदारविन्दयोर्निवेशितं तद्गुणरागियैरिह न ते यमं पाशभृतश्च तद्भटान् स्वप्नेऽपि पश्यन्ति हि चीर्णनिष्कृताः। अत्र चोदाहरन्तीममितिहासं पुरातनं दूतानां विष्णुयमयोः संवादस्तं निबोध मे कान्यकुब्जे द्विजः कश्चिद्दासीपतिरजामिलः नाम्ना नष्टसदाचारो दास्याः संसर्गदूषितः बन्द्यक्षकैतवैश्चौर्यैर्गर्हितां वृत्तिमास्थितः बिभ्रत्कुटुम्बमशुचिर्यातयामास देहिनः एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोत्यगान् महान् राजन्नष्टाशीत्यायुषः समाः तस्य प्रवयसः पुत्रा दश तेषां तु यो वमः बालो नारायणो नाम्ना पित्रोश्च दयितो भृशं सबद्धहृदयस्तस्मिन्नर्भके कलभाषिणी निरीक्षमाणस्तल्लीलां मुमुदे जरठो भृशं भुञ्जानः प्रपिबन् खादन् बालकस्नेहयन्त्रितः भोजयन् पाययन् मूढो न वेदागतमन्तकं स एवं वर्तमानोऽग्नो मृत्युकाल उपस्थिते मतिं चकार तनये बाले नारायणाह्वये सपाशहस्तान् स्त्रीन् दृष्ट्वा पुरुषान् भृशदारुणान् वक्रतुण्डानूर्ध्वरोम्ण आत्मानं नेतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयं प्लावितेन स्वरेणोच्चैराजुहावाकुलेन्द्रियः निशम्य म्रियमाणस्य ब्रुवतो हरिकीर्तनं भर्तुर्नाम महाराज पार्षदाः सहसा पतन् विकर्षतोऽन्तर्हृदयाद्दासीपतिमजामिलं यमप्रेष्यान् विष्णुदूता वारयामासुरोजसा ऊचुर्निषेधितास्तांस्ते वैवस्वतपुरःसराः केयूयं प्रतिषिद्धारो धर्मराजस्य शासनं
कस्य वा कुत आयाताः कस्मादस्य निषेधथ किं देवा उपदेवा वा यूयं किं सिद्धसत्तमाः सर्वे पद्मपलाशाक्षाः पीतकौशेयवाससः किरीटिनः कुण्डलिनो लसत्पुष्करमालिनः सर्वे च नूतनवयसः सर्वे चारुचतुर्भुजाः धनुर्निषङ्गासि गदा शङ्खचक्राम्बुजश्रियः दिशो वितिमिरालोकाः कुर्वन्तस्वेन रोचिषा किमर्थं धर्मपालस्य किङ्करान्नो निषेधथ। श्रीशुक उवाच इत्युक्ते यमदूतैस्तैर्वासुदेवोक्तकारिणः तान् प्रत्यूचुः प्रहस्येदं मेघनिर्ह्रादया गिरा विष्णुदूता ऊचुः यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूत धर्मस्य नस्तत्वं यच्च धर्मस्य लक्षणं कथं स्विध्रियते दण्डः किं वास्य स्थानमीप्सितं दण्ड्याः किं कारिणः सर्वे आहो स्वित्कतिचिन्नृणां यमदूता ऊचुः वेदप्रणिहितो धर्मो ह्यधर्मस्तद्विपर्ययः वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुमा येन स्वधाम्न्यमीभावा रजसत्त्वतमोमयाः गुणनामक्रियारूपैर्विभाव्यन्ते यथा तथं सूर्योऽग्निः खं मरुद्गावः सोमः सन्ध्याहनीदिशः कं कुः कालो धर्म इति ह्येते दैह्यस्य साक्षिणः एतैरधर्मो विज्ञातः स्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति हि भद्राणि विपरीतानि चानघाः कारिणां गुणसङ्गोऽस्ति देहवान्न ह्यकर्मकृत् येन यावान् यथा धर्मो धर्मो वेह समीहितः स एव तत्फलं भुङ्क्ते तथा तावदमुत्र वै यथेह देवप्रवरास्त्रैविध्यमुपलभ्यते भूतेषु गुणवैचित्र्यात् तथान्यत्रानुमीयते वर्तमानोऽन्ययोः कालो गुणाभिज्ञापको यथा एवं जन्मान्ययोरेतद्धर्माधर्मनिदर्शनं मनसैव पुरे देवः पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवानजः यथाग्नस्तमसा युक्त उपास्ते व्यक्तमेव हि न वेद पूर्वमपरं नष्टजन्मस्मृतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदाथ पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तदशोऽश्नुते तदेतच्छोडशकलं लिङ्गं शक्तित्रयं महत् धत्तेऽनुसंसृतिं पुंसि हर्षशोकभयार्तिदां देह्यग्नो जितषड्वर्गो नेच्छन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणाच्छाद्य मुह्यति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म गुणैः स्वाभाविकैर्बलात् लब्ध्वा निमित्तमव्यक्तं व्यक्ताव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा एष प्रकृतिसङ्गेन पुरुषस्य विपर्ययः आसीत् स एव न चिरादीशसङ्गाद्विलीयते अयं हि श्रुतसम्पन्नः शीलवृत्तगुणालयः धृतव्रतो मृदुर्दान्तः सत्यवान् मन्त्रविच्छुचिः गुर्वग्न्यतिथिवृद्धानां शुश्रूषुर्निरहङ्कृतः सर्वभूतसुहृत्साधुर्मितवागनसूयकः एकदा सौवनं यातः पितृसन्देशकृद्विजः आदाय तत आवृत्तः फलपुष्पसमित्कुशान् ददर्शकामिनं कञ्चिच्छूद्रं सह भुजिष्यया पीत्वा च मधुमैरेयं मदाघूर्णितनेत्रया मत्तया विश्लथन्नीव्या व्यपेतं निरपत्रपं क्रीडन्तमनुगायन्तं हसन्तमनयान्तिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगामहृच्छयवशं सहसैव विमोहितः स्तम्भयन्नात्मनात्मानं यावत् सत्वं यथाश्रुतं न शशाक समाधातुं मनो मदनवेपितं तन्निमित्तस्मरव्याजग्रहग्रस्तो विचेतनः तामेव मनसाध्यायन् स्वधर्माद्विररामः तामेव तोषयामास पित्र्येणार्थेन यावता ग्राम्यैर्मनोरमैः कामैः प्रसीदेत यथा तथा विप्रां स्वभार्यामप्रौढां कुले महति लम्भितां विससर्जा चिरात् पापः स्वैरिण्यापाङ्गविद्धधीः यतस्ततश्चोपनिन्ये न्यायतो धनं बभारास्याः कुटुम्बिन्या कुटुम्बं मन्दधीरयम् यदसौ शास्त्रमुल्लङ्घ्य स्वैरचार्यार्यगर्हितः अवर्तत चिरं कालमघायुरशुचिर्मलात् तत एनं दण्डपाणेः सकाशं कृतकिल्बिषं नेष्यामो कृतनिर्वेशं यत्र दण्डेन शुध्यति
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिलोपाख्याने प्रथमोऽध्यायः।